येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिदये नमः। वाक्यकारं प्ररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। तदुक्तेष्वरिभावृचा वैयाकरणसिद्धान्तकौमुदीयं विरच्यते श्रौत्रारन्ती च नैर्गुण्यैर्महर्षिभिर्हर्दिमं तोष्टूयमानोऽप्यगुणो बिभर्विजयतेतराम्। किञ्चिदिव पाठयितुम् इच्छामि। यावत्तैलं तावज्ज्वलनम् इति न्यायेन। ह्यः सनीवन्तर्धभ्रश्च दम्बुशिस्मृजोर्णुभरज्ञपि सनाम् इति दिनद्वयादिदं सूत्रं प्रवर्तते। इवन्तधातुविषये आदौ ज्ञातुम्। भ्रश्चधातोः इवन्तयोः तत्र द्वौ धातु दृष्टौ दुद्यूषति दिदे विशति इति इडागमः विकल्पेन तेन सूत्रेण विधीयते। इत्पक्षे दिदे विशति दुद्यूषति, इडभावपक्षे चोष्षूडन्नासिके च इत्येवम् ऊट् भवति इति विशेषः। एवं सिसे विशति सुस्यूषति। अनन्तरम् इवन्तः समाप्तः। भ्रश्च धातुः अस्ति। भ्रश्च धातु अनेन सूत्रेण इडागमः विकल्पेन भवति इति उक्तम्। तत्रापि भ्रश्चो रोपदयो रमण्यतरस्याम् इति सूत्रेण रमागमः विकल्पेन भवति इति उक्तमेव। तस्मात् इत्पक्षे इडभावपक्षे इति पक्षद्वयं प्रकल्प्य पक्षद्वयेपि रं भवति न भवति इति पुनः भेदः। तत्र इत्पक्षे बिभ्रज्जिषति इति एकं रूपं रमागमाभावपक्षे। रं पक्षे बिभर्जिषति इति रूपम् एतद् इट्पक्षे। इडभावपक्षे बिभ्रक्षति, रमभावपक्षे बिभ्रक्षति, रं पक्षे बिभर्क्षति इति रूपं भवति इति उक्तम्। तदेवं तत् भ्रश्च दम्भु। ततः परं दम्भधातोः प्रसङ्गः। दम्भ इच्छा इति सूत्रम् उपन्यस्तम्। दम्भेः सनि साधु सनिपरतः अचः इकारादेशः ईच्च स्यात्, इच्च ईच्च स्याताम् इति उक्तम्। तत्र इडभावपक्षे एव वक्तव्यं। साधु सनि इत्युक्तत्वात् इच्च विकल्पेन भवति। इत्पक्षे तु दिदम्भिषति इति रूपं भवति। इडभावपक्षे यदा अचः ईकारादेशो भवति तदा धीप्सति इति रूपं भवति। दीप्सते अयं विशेषो वर्तते। सनिमीमागुरफलपशकपतपदामचैस् आपज्ञप्तिर्धामि दम्भ इच्च मुचो कर्मकस्य गुणो वा एतत् सूत्रचतुष्टय विहितकार्यं यदस्ति तद्विषये
अभ्यासलोपः विधीयते अत्र लोपोऽभ्यासस्य इत्यनेन तस्मात् आदौ ईकारादेशे सति ईकारादेशे इत्युक्ते इदानीं ततः पूर्वं दम्भ इत्यत्र सनः किद्वद्भावो वक्तव्यः हलन्ताच्च इत्येवं क्षम्यतां दीम्भ इति जाते दीम्भ सा इत्यवस्थायां सनः किद्वद्भावः उक्तः हलन्ताच्चेति हलन्ताच्च इत्यत्र हल्ग्रहणेन जातिग्रहणं भवति इति उक्तम् अतः कित्वात् नलोपः जायते नकारस्य लोपः भवति ततश्च धीभ इत्यस्ति इदानीं जषन्तत्वम् आश्रित्य भष्भावः सः द्वित्वम् इत्यादिकं यदा क्रियते तदा धीप् धीप् इति जायते तत्र अत्र लोपोऽभ्यासे इति अभ्यासलोपे दीभसा इत्यस्ति चर्त्वे धीप्सा धीप्सति इति रूपं भवति ह्रस्वः इकारः भवति चेत् झिप्सति इति रूपम् इति विशेषः अनन्तरं तत्र प्रसङ्गात् आपलधातुरपि उक्तः आप्तुमिच्छति इत्यत्र ईप्सति इति आप्जप्रधामि इत्यनेन ईकारादेशो भवति इति ईप्सति सनीवन्तर्धभ्रश्च दम्भो श्री दम्भो तावत्पर्यन्तम् अस्माभिः द्रष्टम् श्रीधातुः श्रीधातुः श्री श्रयणे इति धातुः तत्र श्रयितुमिच्छति इत्यर्थे अयं स्टेट् धातुः अतः यद्यपि अजन्तः अस्ति एकाच् अस्ति तथापि अनुदात्तत्वं नास्ति ऊद्रोदन्तैर्यौतिरुक्तुं शींष्णुक्तु श्वेडीं शरिभिः विना इत्युक्तं तस्मात् श्रीधातुं वर्जयित्वा अन्ये तत्र अनिट्कोटौ नास्ति श्रीधातुः तस्मात् सेट् श्रयितुमिच्छति इत्यर्थे सनः नित्यम् इडागमे प्राप्ते श्री इति धातुः तस्मात् सन् प्रत्ययः सनः इडागमे प्राप्ते सनीवन्तर्धभ्रश्च तम्बुरशिस्पृयोर्णभरज्ञपि सनान् तेभ्यः परस्य सनः इड् वा स्यात् इत्युक्तम् अतः इट्पक्षे आदौ पश्यामः सुलभः पक्षः इति कृत्वा श्री इस इत्यस्ति इदानीं जलादिः सन् नास्ति इको झल् इति सूत्रेण किद्वद्भावः न भवति जलादिः सन् नास्ति एवं खलु अतः श्री इस इत्यस्ति सार्धात्कार्धातुः इत्येवं गुणः प्राप्तः तदा संज्ञकोः इति द्वित्वं भवति निर्वचने चेति निषेधे सति संज्ञकोः इति द्वित्वं भवति द्वित्वे सति श्री श्री ईसा इत्यस्ति पूर्वोऽभ्यासः हलादिशेषः ह्रस्वः श्री श्री ईसा इदानीम् उत्तरखण्डे गुणः एकारः अयादेशः शिश्र ईसा ततः सनः षत्वम् इणः परत्वात् शिश्र इषति इति रूपं भवति शिश्र इषति इत्पक्षे इडभावपक्षे किं भवति श्री स इत्यवस्थायाम् इण् भवति तदा जलादिः संलभ्यते तत्र आदौ आर्धात्मकसंज्ञायां सत्यां गुणः प्राप्तः किन्तु अत्र किद्वद्भावः विधीयते इको झल् इत्येवम् इको झल् इत्यस्ति इगन्तः धातुः खलु अस्ति तस्मात् झलादिः सन्नस्ति अतः किद्वद्भावः भवति तस्मात् गुणो नास्ति किन्तु अज्झनगमांसनि इति वर्तते अज्झनगमांसनि इत्येवं दीर्घः भवति श्री अजन्तः धातुः इति कृत्वा अतः श्री इति जाते श्री सा पूर्वोऽभ्यासः ततः पूर्वं संज्ञकोः इति द्वित्वं श्री श्री सा पूर्वोऽभ्यासः हलादिशेषः ह्रस्वः अभ्यासे चर्चा अस्तु प्रकृतिचरां प्रकृतिचरः इत्युक्तम् अतः शकारस्य हकार एव शि
श्री सनः इणः परत्वेन षट्वं शिश्रीष इति प्रकृतिः सिद्धा। सनाद्यन्ताधातवः लटि तिपि शेपि पररूपे शिश्रीषति शिश्रीषाञ्चकार। शिश्रीषति अयं धातुः उभयपदी यद्यपि श्री धातुः अतः उभयपदं भवति। अस्तु, एकविज्ञानेन सर्वं विज्ञातं भवति, तस्मात् परस्मैपदं पश्यामः। शिश्रीषति शिश्रीषाञ्चकार शिश्रीषिता शिश्रीशिष्यति शिश्रीषतु शिश्री अशिश्री अशिश् भवति शिश्रीषतु अशिश्रीषत् शिश्रीषेत् शिश्रीष्यात् अशिश्रिषीष अशिश्रिषीत् अशिश्री अशिश्रीषयिष्यत् इत्येवं रूपाणि भवन्ति दशसु लकारेषु। इन्दत्तं शिश्रीषति शिश्रयिषति। अनन्तरं सनीवन्तर्ध भ्रश्च दम्भु श्री स्मृ स्मृ इति धातुर्वर्तते। स्मृ इति धातुः। स्पृधातोः सन् प्रत्ययः। तत्र सनः इड्विकल्पो भवति। सनीवन्तर्ध भ्रश्च दम्भु शिस्पृशूर्णु भरज्ञपि सनाम् इत्येवम् इड्विकल्पः। इड्विकल्पे सति स्मृ इसा इत्यस्ति। तत्र इत्पक्षे तु रूपे सौकर्यमस्ति। स्मृ इत्यस्ति गुणः भवति। ततः पूर्वं गुणे प्राप्ते गुण एव भवति। अत्र गुणे सति स्वर् इति जायते। स्वर् स्वर् ईसा द्वित्वम्। ततः अलादिशेषः सी स्वर् इसा इणः परत्वेन षत्वं शिस्वरिषति इति रूपं भवति। अत्र सनः किद्वद्भावादिकं नास्ति। अत्र किञ्चित् प्रक्रियायां व्यत्यासः कृतः अस्ति। स्मृ इत्यवस्थायामेव द्वित्वं निर्वचने इति निषेधे स्थिति। ततः पूर्वोऽभ्यासः अभ्याससंज्ञायाम् उरत् इति अभ्यासवर्णस्य अकारादेशो भवति। ततः स्वर् इति जायते। अलादिशेषः ह्रस्वः सा स्मृ। उत्तरखण्डे तु गुणः भवति सार्धातुकार्धातुके इत्यं संज्ञितः इति उक्तं सिस्वर् इसा। सिस्वर् इसा षत्वेनः परत्वेन षत्वे सिस्वरिषति इति रूपं भवति। कोऽपि विशेषः नास्ति। यदा इडागमः न भवति तदा स्मृ सा इत्यस्ति। अस्यां दशायाम् इन् निषेधः इडागमः न भवति इति पक्षः। तदा इको झल् इत्येवं सनः किद्वद्भावः भवति। अतः गुणः नास्ति। गुणो नास्ति चेत् इदानीं स्मृ इत्यस्ति अजन्तः धातुर्वर्तते। अध्यनगमांसनि इत्येवं दीर्घः प्राप्तः दीर्घो भवति। स्मृ इति दीर्घो भवति अध्यनगमांसनि। तत्र रूत इद्धातोः इति गुणस्तु न जायते खलु। रूत इद्धातोः उदोष्ट्य उपदायाश्च उदोष्ट्यपूर्वस्य इत्यस्ति।
ऋकारस्य ऋकारान्तस्य धातोः ऋकारस्य इकारादेशो भवति यथा कीर्तयति कृविक्षेपे कृतसंशब्दने उपधायाश्च कृतसंशब्दने कीर्तयति कृविक्षेपे किरति तत्र भवति उत ओष्ठ्यपूर्वस्य ओष्ठ्यपूर्वः यः ऋकारः अस्ति तस्य तु उकारादेशो भवति अत्र दीर्घऋकारः इदानीं वर्तते अध्यनगमां सनीति दीर्घे सति स्मृ इति जातं सः ऋकारः ओष्ठ्यपूर्वः ओष्ठः कः अस्ति अत्र वकारस्य दन्तोष्ठम् इति खलु वर्तते सकारस्तु न वकारः अस्ति वकारस्य दन्तोष्ठ्यं दन्त्योऽपि ओष्ठ्योऽपि सः तस्मात् ओष्ठ्यपूर्वः ऋकारो वर्तते इत्यतः तस्य ऋकारस्य उक् उत् भवति नाम उकारादेशो भवति सः ऋकारस्य स्थाने जायते इत्यतः रपरः जायते एवञ्च स्व ऋकारस्य उर् स्वर् इति जातं स्वर् स इदानीं संज्ञमोः इति द्वित्वं स्वर् स्वर् पूर्वोऽभ्यासः हलादिशेषः ह्रस्वः सु इति अवशिष्टम् अभ्यासे चर्चा सु स्वर् इत्यस्ति स्वर् स इदानीं रेफवान्तस्य धातोः उपधायाः इको दीर्घः स्यात् हलि इत्यस्ति हलि च उपधायाश्च उपधायाञ्च हलि च उपधायाञ्च तस्य अवकाशो नास्ति अत्र रेफान्तः धातुर्भवति अत्र स्वर् इति रेफवान्तस्य धातोः उपधायाः इको दीर्घः स्यात् हलि हल्लस्य तत्र तु उपधायाञ्च धातोः उपधाभूतयोः रेफवकारयोः हल्परयोः परयोः इकः दीर्घः स्यात् इति उच्यते तस्य अवकाशो नास्ति अत्र तस्मात् हलिच इत्यनेन दीर्घः जायते ततश्च सु स्वोर् स इति जातं सुस्वोर् स इति प्रकृतिसिद्ध तत्र षत्वं भवति इदानीं रेफः इन् प्रत्याहारे अन्तर्भवति तस्मात् इनः परत्वात् सनः सकारस्य षत्वं सुस्वोर्ष एवञ्च अनित्यः ऋकारान्तः धातुर्वर्तते सर्वत्रापि इत्थमेव भवति इडागमाभावे अत्र तु स्मृधातोः इड्विकल्पः उक्तः इडभावपक्षे उक्तं यथा सुस्मूर्षति सुस्मूर्षते याश्रोस्मृतशांसनः इति आत्मनेपदं भवति तत्र सुस्मूर्षते इति एवमेव रूपं भवति उदोष्ठ्यपूर्वस्य तत्र तु ओष्ठ्यः मकारः अस्ति अस्तु एवञ्च सुस्मूर्षति शिस्वरिषति इति रूपद्वयं भवति तदुत्तरं सनीवन्तर्ध ब्रश्ज तम्भु श्रिस्वृ यु इत्यस्ति युमिश्रणे मिश्रणे च अथवा युमिश्रणामिश्रणयोः इति धातुः द्वितीयगणे अस्ति एषः धातुः अयं सेट् यतोहि यद्यपि अजन्तः एकाच् तथापि ऊद्रूदन्तैर्यौति इत्यस्ति अयं द्वितीयगणे प्रविष्टः धातुः अदादौ यौति इत्यस्ति यौति इत्यनेन अयमेव धातुः स्वीक्रियते तस्मात् यु धातुः सेट् अतः सनः इडागमः प्राप्तः तस्मात् सम्प्रत्येति सनः इडागमः प्राप्तः तदा अनेन सनीवन्तर्धभ्रस्यदम्भो शिस्रयोर्णुभरज्ञपिशनाम् इति सूत्रेण इडागमः विकल्पेन भवति इक् पक्षे यु इस इदानीं सार्वधातुकार्धधातुकयोः इत्येवं गुणः प्राप्तः यतः पूर्वं द्विर्वचनेचि इति सूत्रेण द्वित्वनिमित्ते अतिपरे अच आदेशो न स्यात् द्वित्वे कर्तव्ये इत्यस्ति तस्मादत्र गुणस्य निषेधः तदा युशब्दस्यैव द्वित्वं यु यु
ईसा इति वर्तते। पूर्वोऽभ्यासः हलादिशेषः ह्रस्वः। एतत् सर्वं यु इति अकिञ्चित्करं तथापि क्रियते। यु यु इस इत्यस्ति। उत्तरखण्डे गुणः भवति। यतोहि किद्वद्भावः अत्र नास्ति, सनः जलादित्वं नास्ति, इडागमः कृतः खलु, तस्मात् अत्र धातोः गुणः जायते। यो इसा। अनन्तरं यौ अवादेशः, यव इसा। युयविष इति प्राप्तम्। किन्तु तत्र रूपं कथं दत्तमस्ति? यियविशति इत्यस्ति। यि। यतोहि अत्र गुणनिषेधे सति अभ्यासे इदानीं यु इति उकारविशिष्ट एव अस्ति धातुः। तत्र इदानीं संज्ञतः इति संज्ञतः इत्यनेन इत्थं कर्तुं न शक्यते। यियविशते इति रूपं सम्पादय। ओः पुयञ्च परे इति अस्ति। ओः पुयञ्च परे, पुयञ्च परे। धातोरभ्यासस्य उवर्णस्य उवर्णान्तस्य अभ्यासस्य इकारादेशः स्यात्। पवर्ग यण् जकारेषु अवर्णपरेषु परतः। अभ्यासोवर्णस्य इकारादेशः स्यात्। सूत्रार्थः आनुपूर्वी इत्थमेव अस्ति इति न तात्पर्यमुच्यते। अभ्यासे विद्यमानस्य उवर्णस्य इकारादेशः स्यात् पवर्ग यण् जकारेषु अवर्णपरेषु परतः। यण्जि अपरे, पुयण्जि अपरे इत्यस्ति। पुयण्जि इत्यस्ति। पुयण्जिषु अपरेषु परतः। पुयण्जि इति सप्तम्यन्तं वर्तते खलु। पु पवर्गः, यण् यण् प्रत्याहारः, एवं जकारः। एतेषु अकारपरेषु अवर्णपरेषु परतः। एतेषां पवर्गः यण् जकारः, एतेषाम् अग्रे एतेषाम् अनन्तरम् अवर्णः भवेत्। अवर्णपरेषु एतेषु परेषु तत्र नियमः कृतः अस्ति। प्रक्रियादशायाम् अथवा सिद्धरूपे वा परिनिष्ठिते रूपे वा उत्तरखण्डे अकारः यत्र श्रूयते तत्रैव भवति इति। अत्र तु अकारः श्रूयते एव गुणः अवादेशस्य कृतः। तस्मात् अभ्यासस्य पश्यन्तु, अत्र अभ्यासे वर्णः अस्ति। ततः पवर्गयन् जकारेषु यण् अस्ति, अवर्णपरः अस्ति। अवर्णपरे यणिपरे यत्र अभ्यासो वर्णस्य इकारादेशः भवति। तस्मात् यि यीया वीषति इति रूपं सिद्धम्। एतत् कदा? इत्पक्षे। यीयविशति, यीयविषाञ्चकार इत्यादि रूपाणि भवन्ति। इडभावपक्षे इडभावपक्षे यु स इत्यस्ति। सनीवन्तर्ध इति विकल्पेन विधीयते। इडभावपक्षे यु स इत्यस्ति। इदानीम् अज्जनगमां सनीति इको झल् इत्येवं किद्वद्भावः भवति। इदन्तात् झलादिः सन् कित् स्यात्? किद्वद्भावः भवति, गुणः नास्ति। अज्जनगमां सनि इत्येवं दीर्घस्तु जायते। दीर्घे सति यु सा इदानीं द्वित्वं यु यु सा। पूर्वोऽभ्यासः हलादिशेषः ह्रस्वः। यु यु इणः परत्वेन तत्त्वम् इन्नत्र ऊकारः। युयूषति इति रूपं भवति। तदेव रूपं, तत्र कोऽपि विशेषो नास्ति। युयूषति। अत्र तु अभ्यासे उवर्णः अस्ति, अग्रे यण् अस्ति, अवर्णपरत्वं नास्ति। पवर्गयन् जकारेषु अवर्णपरेषु परतः इत्युक्तम्। तस्मात् अवर्णपरत्वाभावात् गणः कस्मिन् परतः अभ्यासोवर्णस्य इकारादेशो नास्ति। युयूषति इत्येव रूपम्। अग्रे गच्छामः। युयूषति यीयविशति। पूर्वं भ्रश्च धातुः अत्र सूत्रे पठितः आसीत्। तत्र प्रक्रियायां कश्चन क्लेशः आसीत्। प्रक्रिया ज्ञाता। इदम् ऊर्णी आच्छादनं। सनीवन्तर्ध भ्रश्च दम्भु श्री स्मृ यु ऊर्णु इति धातुः। अत्रापि क्लेशः अस्ति। ऊर्णै आच्छादने
ऊर्णोति ऊर्णोति ऊर्णुतः ऊर्णुवन्ति इत्यादि रूपाणि भवन्ति। ऊर्णोति अयम् अनेकात् धातुः, अजादिर्धातुः अनेकात्। कथमस्ति? ऊर्णु इति ऊर्णुञ् धातुः ऊर्णु इति वर्तते। सन् प्रत्ययः इत्यतः ऊर्णोतुम् इच्छति इत्यर्थे सन् प्रत्ययः भवति। इदानीम् अयम् अनेकात् धातुः इत्यतः इडागमः पश्यं प्राप्नोति, यतोहि अनुदात्तः यः धातुर्वर्तते एकाचः एव निषेधः भवति। उपदेशे यः एकाच् अनुदात्तस्य ततः परस्य फलादेरार्धातुकस्य इण्णः स्यात् इत्यस्ति। परन्तु अयम् अनेकात् इति कृत्वा सनः इडागमः प्राप्तः, तदा सनीवन्तर्ध इत्यादि सूत्रेण इडागमः विकल्पेन विधीयते। इट्पक्षे सर्वदा मम इट्पक्षः आदौ, ततः इडभावपक्षः इट्पक्षे। परन्तु रूपत्रयम् अत्र भवति, आदौ इडभावपक्षम् अत्र प्रदर्शयति, तथा विशेषः कोऽपि नास्ति। ऊर्णु इत्यस्ति, तत्र सनः इडागमः न भवति, तदेव ग्रन्थे तदेव प्रथमं दर्शितं, तत्र बहुप्रक्रिया न स्यात्। ऊर्णु सा इत्यस्ति। इदानीं अजादेर्द्वितीयस्य इत्येवं नुशब्दस्य द्वित्वं। नुस् इत्यस्य ऊर् नु इति खलु वर्तते, तत्र इदानीं रेफस्य द्वित्वभागित्वं नास्ति, अतः नन्द्राः संयोगादयः। अचः परे नदराः नद्विरुच्यन्ते, संयोगादयः अचः परे नदराः नद्विरुच्यन्ते। ऊर् नुस् इति, नुस् इति एकाच् खलु, द्वितीयः एकाच्, इदानीं तस्य द्वित्वं नुस् नुस् आ। ततः पूर्वं किञ्चित् कार्यं कर्तव्यम् अवशिष्टम्। इदानीम् इको झल् इत्येवं किद्वद्भावः भवति, गुणः नास्ति। अज्झनगमांसनि इति दीर्घस्तु जायते ऊर्णु, तदा नूस् इत्यस्य द्वित्वं। किं जातम्? पूर्वोऽभ्यासः हलादिशेषः ह्रस्वः। ओर्नु नु ऊर्णु नु, अस्य तु रेफात् परत्वं नास्ति, ततः णत्वं नास्ति। ऊर्णु नु स इणः परत्वेन शब्दम् ऊर्णु नूषति इति रूपं भवति। तदेव रूपं प्रदर्शितम्, ऊर्णु नूषति। इत्पक्षे क्लेशः। अत्र इडागमः जायते, जायते चेत् इदानीं पश्यामः, शनैः प्रक्रियां पश्यामः। इदानीं गुणः प्राप्तः, तदा विभाषूर्णोः इति सूत्रं वर्तते। गाङ्गुडादिभ्यो निनिङित् विज इट् विभाषोर्णोः। ऊर्णी धातोः परः इट् विकल्पेन ङिद्भवति इति उच्यते। यदा ङिद्भवति तदा गुणः नास्ति। गुणः नास्ति चेत् नुशब्दस्य द्वित्वम्। इदानीं नुशब्दस्य द्वित्वम् ऊर् नु नु इष इति खलु वर्तते। ऊर्नु नु इष इत्यस्य ङित्वपक्षे उच्यते। तदा ऊर्णु, अत्र तु गुणः न जायते खलु इतः ङित्वात्, तस्मात् ओङादेशो भवति ऊर्णु नुव् इति। अतिष्ठ धातुभ्रवां योर् यङ् अजादिः प्रत्ययः अस्ति, तस्मात् गुणस्य अवकाशो नास्ति, ङित्वमस्ति, तस्मात् ओङादेशो भवति। तदा किं जातं? नुव् इति जातम्। ऊर्णु नुविष इणः परत्वाशर्तुम् ऊर्णु नविशति, ऊर्णु नुविशति इति रूपं सिद्धम्। ऊर्णु नुविशति। अनन्तरम् ऊर्णु नुविशति।
अनन्तरम् ऊर्णु नविशति इति रूपं सम्पाद्यमिदानीम्। इडागमः जायते विभाषोर्णोः इत्युक्तं खलु। ऊर्णी धातोः परस्य इतः ङित्वं वा स्यादिति। ङित्वपक्षे रूपं प्रदर्शितं, ङित्वा भावपक्षे रूपं प्रदर्शनीयं। तत्र इदानीं गुणः प्राप्तः। ऊर्णु इह इत्यस्ति, गुणः प्राप्तः। पूर्वम् अस्माभिः किं क्रियते? द्विर्वचने चेत् गुणे प्राप्ते द्विर्वचने चेत् द्वित्वनिमित्ते अतिपरे अचादेशो न स्यात् इत्येवं निषेधः क्रियते। ततः किं भवति? ऊर्णु इत्यस्य गुणे प्राप्ते निषेधः क्रियते द्विर्वचने चेति। नुशब्दस्यैव द्वित्वम् अत्रापि। अत्रापि नुशब्दस्यैव द्वित्वं। नु नु ईश इत्यस्ति। तदा ऊर्णु उत्तरखण्डे गुणः जायते। इदानीं गुणे अवादेशे ऊर्णु नव इति भवति। ईशा इति जातम् ऊर्णु नविश, ऊर्णु नविशति इति रूपं तु सिद्ध्यति। एवञ्च ऊर्णु नूषति, ऊर्णु नुविशति, ऊर्णु नविशति इति त्रीणि रूपाणि सम्पद्यन्ते। अत्र विचारो वर्तते। को विचारः? तत्र लिखितं न च परत्वाद् गुणावादेशयोः सतोः अभ्यासे उकारो न श्रूयते इति वाच्यम्। एवमस्ति स्थितिः। पश्यन्तु, अत्र मया किं कृतमत्र ऊर्णु इह इत्यत्र द्विर्वचने चेति क्षम्यतां सन्निमोहे इति द्वित्वं भवति वा अथवा सार्धातुकार्धातुकेत्योः इत्येवं गुणः भवति वा इति शङ्कायां द्वित्वं षष्ठस्य प्रथमपादे वर्तते, गुणः सप्तमस्य तृतीयपादे वर्तते। तस्मात् परत्वात् तत्र गुणः वक्तव्यः इति पूर्वपक्षः। न च इह परत्वात् गुण अवादेशयोः। पूर्वं गुणः अवादेशस्य यदा क्रियते तदा किं भवति? ऊर्णौ इति खलु जायते। तदा नव शब्दस्य द्वित्वं कर्तव्यं भवति। ऊर्णौ इति जातं गुणे अवादेशे च सति। यदा गुणः नुशब्दस्य ततः अचि परतः अवादेशो भवति, नव् इति जातम्। ओर् नव नव ईशा। उत्तरखण्डे तु अनन्तरं वा गुणः जायते एव, परन्तु इदानीं पूर्वमेव परत्वात् द्वित्वापेक्षया परत्वात् गुणः अवादेशश्च तयोः कृतयोः इदानीं नव शब्दस्य द्वित्वे ओर् नव नव हलादिशेषः ह्रस्वः इत्यादिकार्ये कृते ऊर्ण न विशति इति खलु स्यात् रूपम्। अभ्यासे उवर्णस्य श्रवणप्रसक्तिर्नास्ति खलु। उकारो न श्रूयेत, अकारस्य श्रवणं भवति। अकारस्य श्रवणं भवति इत्युक्ते सन्नितः इति इत्थं भवति। ऊर्णी न विशति इति खलु प्राप्नोति। अनिष्टं रूपम्, ऊर्णी न विशति इति अनिष्टं रूपं प्राप्नोति इति आक्षेपः। न च परत्वात् गुणावादेशयोः सतोः अभ्यासे उकारो न श्रूयेत इति वाच्यम्। द्विर्वचने च इति सूत्रेण द्वित्वे कर्तव्ये स्थानिरूप अतिदेशात् आदेशनिषेधाद्वा इत्यस्ति। तत्र अस्माभिः पूर्वमेव तत् उक्तं, सर्वत्र द्विर्वचने च इति निषेधो भवति। तत्र किञ्चित् प्रकारान्तरेणापि उक्तम्। इदानीं कथं क्रमः? आदौ द्वित्वं गुणश्च प्राप्तः, तत्र परत्वात् गुणावादेशयोः कृतयोः ऊर्णि न विशति इति रूपं स्यात् इति खलु शङ्का कृता। परन्तु द्विर्वचने च इति निषेधो वर्तते। प्राप्ते द्विर्वचने च इत्यस्य अर्थद्वयं क्रियते। अतः स्थानिवद्भावः, आदेशः स्थानिवत् स्यात्। यतोहि स्थानिवदादेशो नल्विधौ अजः परस्मिन् पूर्वविधौ नपदान्तद्विर्वचन चर्विदिषु अनन्तरं द्विर्वचने इति सूत्रक्रमः अस्ति। इदानीं पूर्वं त्रिभिः सूत्रैः द्वाभ्यां सूत्राभ्यां स्थानिवद्भावः, तृतीयेन सूत्रेण निषेधस्य स्थानिवद्भावस्य निषेधश्च कृतः।
निर्वचने चेति अनुपदमेव पठिते सूत्रे सानिविद्भावनिषेधः एव क्रियते इति एकः पक्षः। सानिविद्भावः क्रियते इति एकः पक्षः। सानिविद्भावः क्रियते इति एकः पक्षः। द्वित्वनिमित्ते अचिपरे आदेशः स्थानिरूपं लभते इति अयमेकः पक्षः वर्तते। द्वित्वनिमित्ते अचि अचादेशो न स्यादिति खलु प्रसिद्धः अर्थः अस्ति। इतः पूर्वं तमेव अर्थमादाय प्रक्रिया उक्ता। अर्थात् उभयतापि क्लेशो नास्ति। यतोहि द्वित्वनिमित्ते अचिपरे अचादेशो न स्यात्, स तु अस्त्येव, गुणः न भवति। गुणे कृतेपि रूपस्थानिविद्भावः भवति। स्थानिरूपं लभते। स्थानिरूपमेव अतिदेशः, रूपातिदेशः इति उच्यते। नौ इति नो इति जाते पुनः तत्र रूपमेव, स्थानिरूपमेव आयाति, नु इत्येव आयाति। अथवा द्विर्वचने चेति स्वीक्रियते द्वित्वनिमित्ते अचिपरे अचादेशो न स्यात् इति, अथवा रूपातिदेशः यत्किञ्चित् भवति। तस्मात् नुशब्दस्यैव द्वित्वम् इति उच्यते। तत्र शङ्का क्रियते। इदानीमत्र द्वित्वनिमित्ते अचिपरे अचादेशो न स्यात् इति खलु वक्तव्यं। तमेव अर्थं स्वीकृत्य गच्छामः। द्वित्वनिमित्ते अचिपरे अचादेशो न स्यात् द्वित्वे कर्तव्ये इत्युक्ते। केन सूत्रेण द्वित्वं क्रियते अत्र? संज्ञको इति सूत्रेण। सूत्रस्य अर्थः कः? सन्नन्तस्य यगन्तस्य द्वित्वं स्यात्, द्वे स्तः इति खलु उच्यते। प्रथमस्य एकाच इत्यादि अस्ति। किन्तु द्वित्वनिमित्तत्वं, द्वित्वनिमित्ते अचिपरे इति निषेधो वक्तव्यः। द्वित्वनिमित्तत्वम् अजः वर्तते वा? द्वित्वनिमित्तत्वं नास्ति, सप्तम्यन्तेन उपात्तत्वं नास्ति। संज्ञोः इति सन्नन्तस्य द्वित्वम् उच्यते। सप्तम्यन्तम् उपात्तं निमित्तम् आदाय अत्र द्वित्वं क्रियते इति नास्ति। सन्नन्तस्य इति भवति। सन्नन्तस्य द्वित्वं भवति इत्युक्ते द्वित्वविधौ उद्देश्यतावच्छेदकत्वं कस्य वर्तते? सन्नन्तस्य वर्तते। द्वित्वनिरूपित द्वित्वनिष्ठविधेयतानिरूपित उद्देश्यतावच्छेदकत्वं सन्नन्तस्य वर्तते। एवं खलु? तस्मात् कार्यत्वं वर्तते। द्वित्वमेव भवति कस्य? सन्नन्तस्य। सन्नन्तस्य स्थानित्वं, कार्यत्वं वर्तते द्वित्वे। कार्ये यः अस्ति सः निमित्तं भवति वा? कार्ये निमित्तं न भवति। यत्र क्वापि भवन्तः पश्यन्तु विपोयणचि यः कार्ये वर्तते, स्थाने वर्तते, सः निमित्तत्वेन क्वापि नाश्रीयते। कार्ये निमित्तत्वेन नाश्रीयते। एवञ्च सन्नन्तमेव कार्ये। तत्र सनः पूर्वम् इडागमः यः अस्ति सः अच्, तस्य द्वित्वनिमित्तत्वं नास्ति। किमस्ति तर्हि? द्वित्वं प्रति कार्यत्वं वर्तते, तस्यैव द्वित्वं भवति। कार्यं यस्य अस्ति सः कार्ये, कार्ये स्थाने इत्यर्थः। इदानीम् अस्य कार्यत्वं वर्तते, अतः निमित्तत्वं नास्ति। कार्ये निमित्ततया नाश्रीयते इति तु सिद्धमेव। तस्मात् अस्य अचः द्वित्वनिमित्तत्वाभावेन द्विर्वचने चीति निषेधः न प्रवर्तते खलु। तस्मात् अवश्यं गुणः प्रवर्तते एव। अवादेशे च कृते नवशब्दस्यैव द्वित्वे अभ्यासी वर्णस्य श्रवणं नास्ति, परन्तु सन्निधः इति ऊर्णि न विशति इति पूर्वोक्तरीत्या अनिष्टरूपं स्यात् इति आक्षेपस्तु वर्तते। तदा उच्यते, परिभाषा वर्तते, कार्ये निमित्ततया नाश्रीयते। तत् इतोपि विशेषणं वर्तते, कार्यमनुभवन् हि कार्ये निमित्ततया कार्ये निमित्ततया नाश्रीयते। किन्तु किञ्चित् कश्चन विशेषो वर्तते, कार्यमनुभवन् कार्ये निमित्ततया नाश्रीयते। एतदर्थमेव तत्र परिभाषेन्दुशेखरे कार्यमनुभवन् इत्यस्य इदमेव प्रयोजनं प्रदर्शितम्। कार्यमनुभवन् कार्ये निमित्ततया नाश्रीयते इत्यर्थः। प्रकृते कार्ये कः? अस्तु, सन्नन्तस्य द्वित्वं भवति इत्युक्ते सन्नन्तस्य सम्पूर्णस्य कार्यत्वम् अस्ति,
अपलपितुं न शक्यते। परन्तु यः कारी यो यः कारी वर्तते स सर्वोऽपि निमित्तत्वेन नाश्रीयते इति न। कार्यमनुभवतः कारिणः निमित्तत्वेन आश्रयणं नास्ति। प्रकृते द्वित्वरूपकार्यं कः अनुभवति? नुशब्दः अनुभवति। इत्यत्र इकारः कार्यमनुभवति वा? कार्यमननुभवन् कार्ये सः। स कार्ये इति सत्यं, परन्तु अस्य भागस्य कार्यनिमित्तत्वं वर्तते, कार्यत्वं, कार्य अनुभवः वर्तते, भागस्य नास्ति। एषः कार्यमनुभवन् कार्ये, एषः कार्ये कार्यमननुभवन् कार्ये। अतः कार्यमनुभवन् हि कार्ये निमित्ततया नाश्रीयते। यत् कार्यम् अनुभवति स एव निमित्तत्वेन नाश्रीयते। एषः कार्यमननुभवन् कार्ये, तस्मात् निमित्तत्वेन आश्रयितुं शक्यते। शक्यते चेत् द्वित्वनिमित्तत्वं वर्तते अचः, निमित्तत्वेन आश्रयितुं शक्यते। अतः द्विर्वचननिमित्ते अचिपरे अजादेषु अनस्य इत्येवं गुणस्य निषेधः क्रियते। गुणनिषेधे सति नुशब्दस्यैव द्वित्वं भवति। एवञ्च अभ्यासे वर्णस्य श्रवणं भवति। ऊर्णु न विशति इति रूपं भवति। परन्तु एतत् इडागमे इडा इट्पक्षे रूपम्, इट्पक्षेऽपि विभाषोर्णोः इति सूत्रेण ङित्वं न भवति इति पक्षः यदा तदा इति। एकवारं ग्रन्थं पठामि। ऊर्णु नुंशति, ऊर्णु नुविशति इति रूपद्वयं जातं। तृतीयं रूपं सम्पादनीयमासीत्, तदा संशयः उत्पन्नः। न च परत्वात् गुण अवादेशयोः सतोः अभ्यासे उकारो न श्रूयेत इति वाच्यम्। द्विर्वचनेचि इति सूत्रेण द्वित्वे कर्तव्ये स्थानिरूपातिदेशात् रूपातिदेशः क्रियते, अथवा आदेशनिषेधाद्वा अच आदेशो न स्यादिति निषेधाद्वा। न च सन्नन्तस्य द्वित्वं प्रति कारित्वात् निमित्तता कथम् इति वाच्यम्। तदा तस्मिन् आक्षेपे सति उच्यते कार्यमनुभवन् हि कार्ये निमित्ततया नाश्रीयते, न तु अननुभवन्नपि इति समाधानम्। न चेह सन् द्वित्वम् अनुभवति, यतोहि सनः द्वित्वं नास्ति। पूर्वभाग द्वितीय एकाद्वस्य इत्युक्तेपि नुशब्दस्यैव द्वित्वं, तस्मात् सनः द्वित्वभागिता नास्ति। कार्यमनुभवन् कार्ये न चेह सन् द्वित्वम् अनुभवति। तस्मात् अत्र द्विर्वचनेचेति निषेधः अवश्यं भवति। अभ्यासे उकारस्यैव श्रवणम्। ऊर्णु न विशति इति रूपम्। अग्रे गच्छामः। एकवारं श्वः चिन्तयन्तु, यदि न ज्ञायते तर्हि पुनः वक्ष्यते, अपेक्षन्ते चेत्। शनीवन्तर्ध भ्रस्ज दम्भु स्विस्मृ यु ऊर्णु इति खलु वर्तते। यूर्णु भर इत्यस्य अनन्तरं भर, भ्रीभरणे, डुभ्रीभरणे इति वा। तत्र भर भ्रू इत्यस्ति। भर्तुमिच्छति, अयं यद्यपि अनिट् धातुः, भर्तुमिच्छति इत्यस्ति विग्रहः। ततश्च सन् प्रत्यये सति भृस इत्यस्ति। इडागमः विकल्पेन भवति इति खलु उच्यते। इत्पक्षं पश्यामः। भवति चेत् इदानीं जलादिः सन् नास्ति, अतः इको झल् इत्यनेन किद्वद्भावो नास्ति। जलादिः सन् नास्ति इत्यतः अध्यनगमांसति दीर्घोऽपि नास्ति। गुणः प्राप्तः सार्धातुकार्धोद्गेत्येवं द्विर्वचने इति निषेधः। ततश्च भ्रशब्दस्यैव द्वित्वं। भ्रू भ्रू ईसा इत्यस्ति। उर पूर्वोऽभ्यासः उरत्, ततः भर् भृ इसा इति जातम्। हलादिशेषः ह्रस्वः। अभ्यासे चर्चा।
संज्ञतः एतेषु कार्येषु कृतेषु बीभृ अत्र गुणः भवति। उत्तरखण्डे गुणः सार्वधातुकार्धधातुके बिभर् इष बिभरिष बिभरिषति इति रूपं सिद्ध्यति, कोऽपि क्लेशो नास्ति। यदा इडागमः न भवति तदा इको झल् इत्येवं किद्वद्भावः भवति, गुणः नास्त्येव। अज्जनगमांसनि इति दीर्घोऽपि जायते ऋकारस्य अजन्तत्वात् धातोः, जलादिः संलभ्यते, तस्मात् दीर्घः भवति, भ्रूसा इति जातम्। इदानीं द्वित्वं, द्वित्वात् प्राक् उदोष्ठ्यपूर्वस्य उपूपद्मानीयानाम् ओष्ठौ इति खलु अस्ति, तस्य ओष्ठ्यपूर्वः ऋकारः वर्तते, ऋतैर्धातोः उपधायास्य उदोष्ठ्यपूर्वस्य इत्येवं। यदा स्पृधातु कृतं तद्वदत्र उकारादेशः कर्तव्यः। ऋकारस्य स्थाने उकारः इत्युक्ते भुर् इति भवति, भुर्। इदानीं द्वित्वं भुर्भुर् सा, पूर्वाभ्यासः हलादिशेषः ह्रस्वः, अभ्यासे चर्चा, तदा भु भुर् सा इति वर्तते। इदानीं हलि च इति दीर्घः, रेफवान्तस्य धातोरुपधायाः इको दीर्घः स्यात् हलि। ततः बुभूरस रेफस्य इणत्वात् इण् प्रत्याहारघटकत्वेन इणः परत्वेन सस्य शः बुभूर्ष बुभूर्षति इति रूपं भवति। बिभर्षति बुभूर्षति इति रूपद्वयम्। अनन्तरं ज्ञपधातुः वर्तते, तद्विषये कश्चन विशेषो वर्तते। यतोहि ज्ञप इत्यत्र चुरादौ एकः ज्ञपमिच्छा इति वर्तते, साक्षात् पठितः। चुरादौ तु स्वार्थिकः णिच् भवति, ज्ञपयति इति, ज्ञपमिच्छा इत्यस्ति। तत्र ज्ञपमिच्छा इत्युक्ते ज्ञप् इति साक्षात् धातुः एकः, णिचं लभते। एवं घटादिषु एकः वर्तते, मारणतोषणनिशामनेषु ज्ञा इत्यस्ति, ज्ञाधातुः। तत्र मित्प्रकरणे घटादयो मितः इति उक्त्वा मारणतोषणनिशामनेषु ज्ञ, एतेषु अर्थेषु ज्ञाधातुः मिद्भवति। यदा णिच् क्रियते तदा मित्वं लभते सः, सोऽपि ज्ञप्ति मितां ह्रस्वः, ज्ञाधातोः णिचिषति। अर्तिह्रीव्लिक्ष्माय्यातां पुङ्गौ इत्येवं पुगागमे सति ज्ञाप् इति जाते। इदानीं मितां ह्रस्व, अयं मित् खलु, मितां ह्रस्व इति ज्ञप् इति भवति। सः ज्ञप इति साक्षात् पठितः यः चौरादिकः अस्ति सः एवं मारणतोषणनिशामनेषु ज्ञा इत्येवं मित्वं प्राप्तः यः, तस्मात् पुकि ह्रस्वे सति निष्पन्नः ज्ञप् इति उभयोर्ग्रहणम्। अर्थान्तरे न भवति, मारणतोषणनिशामनेषु अर्थेषु सः मिद्भवति। अन्यस्मिन् अर्थे तत्र तु ज्ञापि इत्येव भवति, ज्ञापयति, अन्यत् तद् ज्ञपयति। तत्र इदानीं णेन्तात्, एवं णेन्तः धातुः, यतोहि मित् भवति इत्युक्ते णेन्तेव खलु कर्तव्यं, णेन्तः। चौरादिकस्तु स्वार्तिकनिजन्तः, उभयोः निजन्तत्वेन ज्ञपि इति इकारान्तः धातुः इदानीं लभ्यते। तस्मात् सन्प्रत्ययः ज्ञापयितुमिच्छति इत्यर्थे। अद्य अत्रैव विरन्तुमिच्छामि, श्वः द्रक्ष्यामः एतस्य धातोर्विषये। हरि ओम्। कोऽपि कापि जिज्ञासा, कोऽपि संशयः, कोऽपि प्रश्नो वा यदि स्यात् तर्हि प्रष्टुम् अर्हन्ति। विच्छिन्नसंशयाश्चेत् विरन्तुमिच्छामि। हरि ओम्। श्रूयते? श्रूयते गुरु। अद्य मङ्गलं कुर्मो वा अत्र?
श्रोत्रारहन्ति जनैर्गुण्यैर्महर्षिभिरर्दिनं दोष्टूयमानोऽप्यगुणविभुर्विजयते तरा